हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदग्ं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येशानो जगन्नेनाधिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्य मृतं देवे त्रिपादोर्ध्व उदय पुरुषः पादोऽस्येह भवत् पुनः ततो विक्ष्वं व्यक्रामत्साशनानशनि अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वहुतः संभृतं प्रेखदाज्यम् पशुंस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतऋचः सामाने जगन्निर छन्दाघोषे जगन्निर तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावो जगन्निर तस्मात् तस्माज्जाता अजावयः तं जगन्यं बरेखे प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च ये यत्पुरुषं व्यदधो कथिता व्यकल्पयन् मुखं किमस्यासीत् किं बाहो किमोरोपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुरारण्यः कृतः ओरो तदस्य जद्वैश्यः पद्भ्याघोषोद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षो शीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यङ्घ्रेघ्म इदमः शरद्धवे सप्तास्यासन्नपरिधायस्त्रे सप्त समेधाः कृताः देवा जज्ञन् तन्नवाना अभदनन्न पुरुषं पशुं जगन्येन जगन्यमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरस च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा वेदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात्। तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्रह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्या तस्य देवा असन्वशे श्रेष्ठ ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यातम् इषणन्निखाणमुम्म एखाण सर्वलोकम् एखाण।